श्रीनारायण अष्टोत्तरशतनामावलिः। ॐ नारायणाय नमः। ॐ नराय नमः। ॐ शौरये नमः। ॐ चक्रपाणये नमः। ॐ जनार्दनाय नमः। ॐ वासुदेवाय नमः। ॐ जगद्योनये नमः। ॐ वामनाय नमः। ॐ ज्ञानपञ्जराय नमः। ॐ श्रीवल्लभाय नमः। ॐ जगन्नाथाय नमः। ॐ चतुर्मूर्तये नमः। ॐ चतुर्भुजाय नमः। ॐ देवदेवाय नमः। ॐ शङ्कराय नमः। ॐ गरुडध्वजाय नमः। ॐ नारसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्वयंभुवे नमः। ॐ भुवनेश्वराय नमः। ॐ श्रीधराय नमः। ॐ देवकीपुत्राय नमः। ॐ पार्थसारथये नमः। ॐ अच्युताय नमः। ॐ शङ्खपाणये नमः। ॐ परञ्ज्योतिषे नमः। ॐ आत्मज्योतिषे नमः। ॐ अचञ्चलाय नमः। ॐ श्रीवत्साङ्काय नमः। ॐ अखिलाधाराय नमः। ॐ सर्वलोकपतये नमः। ॐ प्रभवे नमः। ॐ त्रिविक्रमाय नमः। ॐ त्रिधाम्ने नमः। ॐ करुणाकराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वगाय नमः। ॐ सर्वस्मै नमः। ॐ सर्वेशाय नमः। ॐ सर्वसाक्षिकाय नमः। ॐ हरये नमः। ॐ शारङ्गिणे नमः। ॐ हराय नमः। ॐ शेषाय नमः। ॐ हलायुधाय नमः। ॐ सहस्रबाहवे नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ अक्षराय नमः। ॐ शराय नमः। ॐ गजारिघ्नाय नमः। ॐ केशवाय नमः। ॐ केशिमर्दनाय नमः। ॐ कैटभारये नमः। ॐ अविद्यारये नमः। ॐ कामदाय नमः। ॐ कमलेक्षणाय नमः। ॐ हंसशत्रवे नमः। ॐ अधर्मशत्रवे नमः। ॐ काकुत्स्थाय नमः। ॐ खगवाहनाय नमः। ॐ नीलाम्बुदद्युतये नमः। ॐ नित्याय नमः। ॐ नित्यतृप्ताय नमः। ॐ नित्यानन्दाय नमः। ॐ सुराध्यक्षाय नमः। ॐ निर्विकल्पाय नमः। ॐ निरञ्जनाय नमः। ॐ ब्रह्मण्याय नमः। ॐ पृथिवीनाथाय नमः। ॐ पीतवाससे नमः। ॐ गुहाश्रयाय नमः। ॐ वेदगर्भाय नमः। ॐ विभवे नमः। ॐ विष्णवे नमः। ॐ श्रीमते नमः। ॐ त्रैलोक्यभूषणाय नमः। ॐ यज्ञमूर्तये नमः। ॐ अमेयात्मने नमः। ॐ वरदाय नमः। ॐ वासवानुजाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जितक्रोधाय नमः। ॐ समदृष्टये नमः। ॐ सनातनाय नमः। ॐ भक्तप्रियाय नमः। ॐ जगत्पूज्याय नमः। ॐ परमात्मने नमः। ॐ असुरान्तकाय नमः। ॐ सर्वलोकानामन्तकाय नमः। ॐ अनन्ताय नमः। ॐ अनन्तविक्रमाय नमः। ॐ मायाधाराय नमः। ॐ निराधाराय नमः। ॐ सर्वाधाराय नमः। ॐ धराधराय नमः। ॐ निष्कलङ्काय नमः। ॐ निराभासाय नमः। ॐ निरामयाय नमः। ॐ भक्तवश्याय नमः। ॐ महोदाराय नमः। ॐ पुण्यकीर्तये नमः। ॐ पुरातनाय नमः। ॐ श्रीपतये नमः। ॐ लक्ष्मीनाथाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ लक्ष्मीनारायणस्वामिने नमः। ॐ नारायणाय नमः। ॐ नराय नमः। ॐ शौरये नमः। ॐ चक्रपाणये नमः। ॐ जनार्दनाय नमः। ॐ वासुदेवाय नमः। ॐ जगद्योनये नमः। ॐ वामनाय नमः। ॐ ज्ञानपञ्जराय नमः। ॐ श्रीवल्लभाय नमः। ॐ जगन्नाथाय नमः। ॐ चतुर्मूर्तये नमः। ॐ चतुर्भुजाय नमः। ॐ देवदेवाय नमः। ॐ शङ्कराय नमः। ॐ गरुडध्वजाय नमः। ॐ नारसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्वयंभुवे नमः। ॐ भुवनेश्वराय नमः। ॐ श्रीधराय नमः। ॐ देवकीपुत्राय नमः। ॐ पार्थसारथये नमः। ॐ अच्युताय नमः। ॐ शङ्खपाणये नमः। ॐ परञ्ज्योतिषे नमः। ॐ आत्मज्योतिषे नमः। ॐ अचञ्चलाय नमः। ॐ श्रीवत्साङ्काय नमः। ॐ अखिलाधाराय नमः। ॐ सर्वलोकपतये नमः। ॐ प्रभवे नमः। ॐ त्रिविक्रमाय नमः। ॐ त्रिधाम्ने नमः। ॐ करुणाकराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वगाय नमः। ॐ सर्वस्मै नमः। ॐ सर्वेशाय नमः। ॐ सर्वसाक्षिकाय नमः। ॐ हरये नमः। ॐ शारङ्गिणे नमः। ॐ हराय नमः। ॐ शेषाय नमः। ॐ हलायुधाय नमः। ॐ सहस्रबाहवे नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ अक्षराय नमः। ॐ शराय नमः। ॐ गजारिघ्नाय नमः। ॐ केशवाय नमः। ॐ केशिमर्दनाय नमः। ॐ कैटभारये नमः। ॐ अविद्यारये नमः। ॐ कामदाय नमः। ॐ कमलेक्षणाय नमः। ॐ हंसशत्रवे नमः। ॐ अधर्मशत्रवे नमः। ॐ काकुत्स्थाय नमः। ॐ खगवाहनाय नमः। ॐ नीलाम्बुदद्युतये नमः। ॐ नित्याय नमः। ॐ नित्यतृप्ताय नमः। ॐ नित्यानन्दाय नमः। ॐ सुराध्यक्षाय नमः। ॐ निर्विकल्पाय नमः। ॐ निरञ्जनाय नमः। ॐ ब्रह्मण्याय नमः। ॐ पृथिवीनाथाय नमः। ॐ पीतवाससे नमः। ॐ गुहाश्रयाय नमः। ॐ वेदगर्भाय नमः। ॐ विभवे नमः। ॐ विष्णवे नमः। ॐ श्रीमते नमः। ॐ त्रैलोक्यभूषणाय नमः। ॐ यज्ञमूर्तये नमः। ॐ अमेयात्मने नमः। ॐ वरदाय नमः। ॐ वासवानुजाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जितक्रोधाय नमः। ॐ समदृष्टये नमः। ॐ सनातनाय नमः। ॐ भक्तप्रियाय नमः। ॐ जगत्पूज्याय नमः। ॐ परमात्मने नमः। ॐ असुरान्तकाय नमः। ॐ सर्वलोकानामन्तकाय नमः। ॐ अनन्ताय नमः। ॐ अनन्तविक्रमाय नमः। ॐ मायाधाराय नमः। ॐ निराधाराय नमः। ॐ सर्वाधाराय नमः। ॐ धराधराय नमः। ॐ निष्कलङ्काय नमः। ॐ निराभासाय नमः। ॐ निरामयाय नमः। ॐ भक्तवश्याय नमः। ॐ महोदाराय नमः। ॐ पुण्यकीर्तये नमः। ॐ पुरातनाय नमः। ॐ श्रीपतये नमः। ॐ लक्ष्मीनाथाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ लक्ष्मीनारायणस्वामिने नमः। ॐ नारायणाय नमः। ॐ नराय नमः। ॐ शौरये नमः। ॐ चक्रपाणये नमः। ॐ जनार्दनाय नमः। ॐ वासुदेवाय नमः। ॐ जगद्योनये नमः। ॐ वामनाय नमः। ॐ ज्ञानपञ्जराय नमः। ॐ श्रीवल्लभाय नमः। ॐ जगन्नाथाय नमः। ॐ चतुर्मूर्तये नमः। ॐ चतुर्भुजाय नमः। ॐ देवदेवाय नमः। ॐ शङ्कराय नमः। ॐ गरुडध्वजाय नमः। ॐ नारसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्वयंभुवे नमः। ॐ भुवनेश्वराय नमः। ॐ श्रीधराय नमः। ॐ देवकीपुत्राय नमः। ॐ पार्थसारथये नमः। ॐ अच्युताय नमः। ॐ शङ्खपाणये नमः। ॐ परञ्ज्योतिषे नमः। ॐ आत्मज्योतिषे नमः। ॐ अचञ्चलाय नमः। ॐ श्रीवत्साङ्काय नमः। ॐ अखिलाधाराय नमः। ॐ सर्वलोकपतये नमः। ॐ प्रभवे नमः। ॐ त्रिविक्रमाय नमः। ॐ त्रिधाम्ने नमः। ॐ करुणाकराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वगाय नमः। ॐ सर्वस्मै नमः। ॐ सर्वेशाय नमः। ॐ सर्वसाक्षिकाय नमः। ॐ हरये नमः। ॐ शारङ्गिणे नमः। ॐ हराय नमः। ॐ शेषाय नमः। ॐ हलायुधाय नमः। ॐ सहस्रबाहवे नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ अक्षराय नमः। ॐ शराय नमः। ॐ गजारिघ्नाय नमः। ॐ केशवाय नमः। ॐ केशिमर्दनाय नमः। ॐ कैटभारये नमः। ॐ अविद्यारये नमः। ॐ कामदाय नमः। ॐ कमलेक्षणाय नमः। ॐ हंसशत्रवे नमः। ॐ अधर्मशत्रवे नमः। ॐ काकुत्स्थाय नमः। ॐ खगवाहनाय नमः। ॐ नीलाम्बुदद्युतये नमः। ॐ नित्याय नमः। ॐ नित्यतृप्ताय नमः। ॐ नित्यानन्दाय नमः। ॐ सुराध्यक्षाय नमः। ॐ निर्विकल्पाय नमः। ॐ निरञ्जनाय नमः। ॐ ब्रह्मण्याय नमः। ॐ पृथिवीनाथाय नमः। ॐ पीतवाससे नमः। ॐ गुहाश्रयाय नमः। ॐ वेदगर्भाय नमः। ॐ विभवे नमः। ॐ विष्णवे नमः। ॐ श्रीमते नमः। ॐ त्रैलोक्यभूषणाय नमः। ॐ यज्ञमूर्तये नमः। ॐ अमेयात्मने नमः। ॐ वरदाय नमः। ॐ वासवानुजाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जितक्रोधाय नमः। ॐ समदृष्टये नमः। ॐ सनातनाय नमः। ॐ भक्तप्रियाय नमः। ॐ जगत्पूज्याय नमः। ॐ परमात्मने नमः। ॐ असुरान्तकाय नमः। ॐ सर्वलोकानामन्तकाय नमः। ॐ अनन्ताय नमः। ॐ अनन्तविक्रमाय नमः। ॐ मायाधाराय नमः। ॐ निराधाराय नमः। ॐ सर्वाधाराय नमः। ॐ धराधराय नमः। ॐ निष्कलङ्काय नमः। ॐ निराभासाय नमः। ॐ निरामयाय नमः। ॐ भक्तवश्याय नमः। ॐ महोदाराय नमः। ॐ पुण्यकीर्तये नमः। ॐ पुरातनाय नमः। ॐ श्रीपतये नमः। ॐ लक्ष्मीनाथाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ लक्ष्मीनारायणस्वामिने नमः। श्रीनारायण अष्टोत्तरशतनामावलिः श्रीनारायणार्पणमस्तु।